नमस्कारः सरस्वतीमस्तुभ्यमुदितं विद्यारम्भं करिष्यामि। सर्वे शृण्वन्तः सन्ति इति भावयामि। सर्वेषां स्वागतं, नमस्कारः। अद्य अस्माकं कक्षासरण्याः अन्तिमदिनमस्ति। पुनः कदाचित् एकवारं समारोपे मेलनं भवितुमर्हति। ह्यः एव यथा उक्तम्, अद्य कथायाः पञ्चकथाः यथा ह्यः दृष्टाः, अद्य वयं षष्ठं कथां षष्ठीं कथां पठामः अथवा पश्यामः, पुनःस्मरणं कुर्मः। चतुरः शशकः इति कथायाः नाम अस्ति। कोऽपि जनाः आगच्छन्तः सन्ति, परन्तु समापनीयं वयम् आरम्भं कुर्मः। आदौ वयं पञ्चकथाः ह्यः सारांशदृष्ट्या दृष्टवन्तः। अद्य षट् सप्त अष्ट नव दश एवं दशकथानां सारांशरूपेण वेगेन एकवारं पुनःस्मरणं कुर्मः। षष्ठी कथा अस्ति चतुरः शशकः इति। शशकः अथवा शशः इति अत्र समानः अर्थः। शशः कथं स्वस्य चातुर्येण कथं कार्यं साधयति इति अत्र कथायां निरूपितमस्ति। कस्मिंश्चित् अरण्ये एकः सिंहः आसीत्, भासुरक नाम सिंहः आसीत्। सः अतीवसिंहः इत्युक्ते तस्य महती शक्तिः, मृगेषु तादृशः दृढः अस्ति सः। सः कदाचित् किं करोति स्म, सर्वदा मृगे विद्यमानान् क्षम्यताम् अरण्ये विद्यमानान् मृगान् प्रतिदिनं मारयति स्म, मारयित्वा सः खादति स्म। कः? भासुरकः, सिंहः। एवं सर्वान् प्राणिनः सः पीडयति स्म। एतेन सर्वे मृगाः दुःखिताः आसन्, सर्वे प्राणिनः अत्यन्तं दुःखिताः आसन्। कदा मम मरणं भविष्यति इति ते दुःखिताः आसन्। अतः कदाचित् ते सिंहस्य समीपं गत्वा एकं काम्प्रमैस् करणीयं खलु, सन्धिः, सन्धिः इति वदामः। सन्धिः इत्युक्ते सवर्णदीर्घसन्धिः, गुणसन्धिः न। एवं एक तयोर्मध्ये एव एक नियमः, एवं प्रतिदिनं भवान् सर्वान् प्राणिनः मा पीडयतु, भवतः निमित्तं प्रतिदिनम् एकैकं मृगम् अथवा एकैकं प्राणिनं वयं प्रेषयामः, तत् खादित्वा त्वं तृप्तो भव, प्रतिदिनं सर्वान् मा पीडयतु इति सर्वे प्राणिनः उक्तवन्तः। अस्तु इति सिंहः अङ्गीकरोति। एवमेव अत्र वयं बकासुरस्य बकासुरवधः कथायामपि पश्यामः पुरा इतिहासेषु, तथैव अत्रापि सिंहस्य कथा। एतद् एताम् एतां स्थितिं शशः कथं स्वस्य बुद्धिमत्तया चातुर्येण समस्यापरिहारं कथं करोति इत्येव अस्याः कथायाः नीतिः, वैशिष्ट्यं च। एवं भवते एकः मृगः पर्याप्तः किल प्रतिदिनम् आहारार्थम् इति उक्तवन्तः। सिंहः अपि तद् अङ्गीकरोति, अस्तु इति। अनन्तरं किं भवति, प्रतिदिनं ते एकैकं मृगं प्रेषयन्ति, अस्तु इति एषः अपि अङ्गीकरोति। सिंहः अन्यमृगान् न पीडयति। कदाचित् किं भवति, एवं जातिक्रमेण तेषां प्राणिषु अपि शशः भवति, अन्यः कोऽपि मर्कटः भवति, एवं भिन्नभिन्नजातयः भवन्ति। तथा अन्ये अद्य मम पर्यायः नास्ति खलु, मया गन्तव्यं नास्ति भासुरकस्य आहारार्थं, सिंहस्य आहारार्थम् इति अन्ये प्राणिनः भयेन विना सञ्चरन्ति। एकस्मिन् दिने किम् अभवत्, एकस्य शशकस्य पर्यायः आगतः, तेन गन्तव्यं तद्दिने भासुरकस्य सिंहस्य आहारार्थं तेन गन्तव्यं। किन्तु सः अतीव दुःखितः, अद्य मम मरणं भविष्यति खलु, मया गन्तव्यं सिंहस्य आहारः भवेयम् इति तस्य अत्यन्तं दुःखं शशकस्य। सः एवं गमनसमये पश्यति मार्गे एकः कूपः आसीत्। कूपस्य उपरि एव सः गच्छन् स्वस्य आत्मनः प्रतिबिम्बं पश्यति। यथा वयं दर्पणं पश्यामः चेत् अस्माकं प्रतिबिम्बमेव दृश्यते, प्रति स्फुरणं भवति, तथा यथा कूपे जलं भवति, जलस्य अन्तः एवं पश्यामः चेत् अस्माकं प्रतिबिम्बं दृश्यते। एषः
शशकः कूपे आत्मनः प्रतिबिम्बं पश्यति। तदा तस्य मनसि एकः उपायः स्फुरति। सः वस्तुतः दुःखेन प्रस्थितः, अद्य मम मरणं भविष्यति, सिंहः बासुरकः सिंहः मां खादिष्यति इति सः चिन्तयन् प्रस्थितः। इदानीं स्वस्य प्रतिबिम्बं दृष्ट्वा तस्य मनसि कश्चन उपायः स्फुरितः। किं चिन्तयति सः शशकः? एतं भासुरकं सिंहम् एतस्मिन् कूपे अहं पातयिष्यामि इति चिन्तयित्वा सः विलम्बेन भासुरकसमीपं गच्छति। किञ्चित् समये न गच्छति, तस्य भोजनसमये आहारसमये न गच्छति, किञ्चित् विलम्बेन गच्छति। एवमेव तत्र वयं बकासुरवधकथायामपि पश्यामः, भीमः कथं तत्र तस्य वधं करोति इति। एवं भासुरकसमीपं गतवान् शशकः। अद्य मृगः अथवा प्राणी मम आहारार्थं समये नागतः, युक्ते समये, अस्माकमपि एक भोजनस्य समयः निश्चितः भवति खलु, तथा भासुरकस्यापि निश्चितः समयः अस्ति, युक्ते समये, योग्ये समये, रैट् टैम् इति वदामः खलु, नागतः इति सः अत्यन्तं क्रुद्धः, बुभुक्षितः, कुपितः च। कः? भासुरकः। शशकः किं करोति? मन्दं मन्दं गत्वा तम् अत्यन्तं श्रद्धया प्रणम्य तस्य पुरतः तिष्ठति। कः तिष्ठति? शशः सिंहस्य पुरतः तिष्ठति। सिंह कुपितः भवति, सिंहः कुपितः भवति, किमर्थं विलम्बेन आगतः, समये एव, योग्ये समये आगन्तव्यम् इति भवतः ज्ञानं नास्ति वा, किमर्थम् एतावन् विलम्बः? अतः इतः परं किं करोमि, भवन्तं खादित्वा अन्यमृगानपि अन्यप्राणिनः अपि मारयिष्यामि इति सः शशकं तर्जयति। भासुरकः सिंहः शशकं तर्जयति। तदा शशकः अत्यन्तं सविनयं वदति, अत्र विनयेन वदति किमिति, अत्र मम कोऽपि अपराधः नास्ति, मम कोऽपि दोषः नास्ति, किम् अभवत् आगमनमार्गे, तत्र भवतः समीपं समये आगन्तव्यमित्येव अहं प्रस्थितः, योग्ये समये आगन्तव्यमित्येव अहं वस्तुतः प्रस्थितः, किन्तु मार्गे अन्यः एकः सिंहः आसीत्, सः सिंहः मां पृच्छति कुत्र गच्छसि इति। तदा अहम् उक्तवान् एवं भासुरक नामक सिंहस्य आहारार्थं गच्छन् अस्मि इति अहं यदा उक्तवान्, तदा सः अपरः सिंहः वदति, एतद् मम अरण्यम्, अत्र सर्वे मृगाः सर्वे प्राणिनः मम आज्ञामेव पालयेयुः, सर्वैः अवश्यं मम आर्डर् एव, मम आज्ञा एव पालनीया। सः भासुरकः कुत्र अस्ति? सः प्रायः वास्तविकसिंहः न, चोरसिंहः, सः डुप्लिकेट् इति वयं वदामः खलु, तथा वक्तुं शक्यते, चोरसिंहः भवेत्, भवान् तम् अत्र आनयतु इति उक्तवान् इति कः वदति? शशकः भासुरकसमीपे वदन्नस्ति, एवं मम आगमनमार्गे अन्यः सिंहः लब्धः, सः एवम् उक्तवान् इति वदति, तम् आनयतु अत्र, आवयोर्मध्ये वयं युद्धं कुर्मः, युद्धे यः जयं प्राप्नोति सः एव भवन्तं खादतु। इदानीं सिंहद्वयम् अस्ति इति तात्पर्यं, तत्र वस्तुतः सिंहद्वयं नास्ति, यः शशकस्य शशस्य उपायः, अतः तम् अत्र आनयतु। वस्तुतः शशः किं चिन्तयन्नस्ति? भासुरकम् अस्मिन् कूपे पातयित्वा मारयिष्यामि इति तस्य उपायः। एवं तस्य सूचनानुसारम् अहम् अत्र आगतवान्, अत एव विलम्बः अभवत् इति सः उक्तवान्। तदा एषः वस्तुतः भासुरकः सिंहः यः आसीत् सः पृच्छति, एवं वा, तर्हि इदानीमेव मारयामि, कुत्र अस्ति सः, प्रदर्शयतु इति भासुरकः शशकं वदति। तदा शशकः तं भासुरकं सिंहं कूपसमीपं नीत्वा कूपं दर्शयति। कूपे वा, नद्यां वा, जलं वा, यदा वयं पश्यामः स्वस्य प्रतिबिम्बमेव दृश्यते तत्र सहजतया। एवं शशः किं करोति? भासुरकं नीत्वा कूपे दर्शयति, पश्यतु इति वदति। भासुरकः तत्र जले पश्यति, आत्मनः प्रतिबिम्बमेव दृष्ट्वा क्रोधेन सः गर्जति, तस्य महान् कोपः, सः गर्जनं करोति। कूपात् इतोपि उच्चैः, सहजतया सः कूपः इत्यतः किं भवति, प्रतिध्वनिः भवति, एको भवति, अस्माकं ध्वनिः एव पुनः श्रूयते, स प्रतिध्वनिः इति। तस्य यदा सः उच्चैः गर्जितवान्, ततः प्रतिध्वनिः आगतः, कुतः? कूपतः। तदा भासुरकः तं प्रतिबिम्बमेव
वस्तुतः तस्य प्रतिबिम्बं जले दृश्यते, किन्तु सः किं चिन्तयति, सस्य प्रतिबिम्बः एव मम इदानीं प्रतिस्पर्धी अस्ति इति, कॉम्पिटेटर् अस्ति सः, इदानीम् आवाम् उभौ सिंहौ स्वः इति सः चिन्तयति, इति चिन्तयित्वा तस्य उपरि आक्रमणं कुर्वन् कर्तुम् उद्युक्तः किं करोति, कूपे पतिष्यति। तस्य उपरि आक्रमणं करणीयं चेत् तत्र गन्तव्यं, कूपे पतित्वा जले निमग्नः अभवत्, मृतश्च अभवत्। एवं शशकस्य उपायः फलितः, तस्य उपायः सक्सेस् अभवत्। यत् चिन्तितवान् आसीत् भासुरकं सिंहम् एतस्मिन् कूपे पातयिष्यामि इति, तथैव सः कर्तुं शक्तः। ततः परं तद्दिनादारभ्य सर्वे मृगाः, सर्वे प्राणिनः निरातङ्काः अभवन्। इदानीं तेषां कोऽपि आतङ्कः नासीत्, कापि भीतिः नासीत्, सर्वे निरातङ्केन जीवनं कृतवन्तः। एवं सर्वे कस्यचित् शशकाः सर्वे मिलित्वा, शशकस्य शशजातिः सर्वे मिलित्वा जलाशयसमीपे ते कुत्रचित् सुखेन निवसन्ति स्म इति, अत्र चतुरः शशकः इति कथायामेव एकः भागः इति वक्तुं शक्यते, अत्र काचित् कथा समाप्ता इति वक्तुं शक्यते। एवं कश्चन कालः अतीतः, अग्रे पुनः किं भवति, कदाचित् किम् अभवत्। एवं भासुरकसिंहस्य कथा समाप्ता अस्यामेव कथायाम्, अपरः एषः एव चतुरः शशकः किं करोति, तत्र अग्रे गजस्य, गजयूथस्य कथा आगच्छति। कदाचित् किम् अभवत्, अनावृष्टिः आसीत्, नाम वृष्टिः न आसीत्, वृष्टिपदस्य अतिवृष्टिः अनावृष्टिः इति एवं पदप्रयोगः क्रियते। अनावृष्टिः चेदपि क्लेशः, अतिवृष्टिः भवति चेदपि प्रवाहः भवति तदापि क्लेशः। कदाचित् अनावृष्टिः अभवत्, जलं नासीत्, तत्कारणतः सर्वे जलाशयाः शुष्काः अभवन्। शुष्काः इत्युक्ते ड्रै अभवत्, जलं नास्ति चेत् किं भवति। तदा शशकानां जलाशये केवलं जलम् आसीत्, बहुत्र जलं न आसीत्। सामान्यतः सम्मर् सीजन् मध्ये, ग्रीष्मकाले बहुत्र एवं भवति, कुत्रचित् कूपे जलं न भवति, जलाशये जलं न भवति। एवं यत्र शशकाः निवसन्ति स्म सुखेन, तत्र केवलं जलमासीत्, बहुत्र नासीत्। तस्मिन् समये किम् अभवत्, एकस्मिन् दिने महान् गज, तस्मिन् वने यत्र एते वसन्ति स्म, गजयूतः आसीत्। यूतः इत्युक्ते पूर्वं मया उक्तं, पूर्वं कथा श्रावणसमये समूहः इत्यर्थः, गजगणः। अत्र गजानां नायकः आसीत्, चतुर्दन्तः आसीत्, सः कदाचिदानीं तत्र जलं नास्ति खलु, अतः किं कृतवन्तः ते सर्वे, अत्र आगतवन्तः पुरातनं। एवं स गजयूतः, नाम गजाः सर्वे मिलित्वा यत्र शशकाः निवसन्ति स्म सुखेन निरातङ्कया निर्भीत्य तत्र आगत्य ते सन्तुष्टाः जले सम्यक् क्रीडितवन्तः। जले ते क्रीडन्ति चेत् किम् अभवत्, तदा तेषां गजानां महाशरीरयुक्ताः गजाः भवन्ति, तेषां सञ्चारेण पादाघातेन च बहवः शशकाः, शशकानां पादाः भग्नाः, केषाञ्चन कटयः भग्नाः, तेषां केचित् मृताः अपि, एवं बहु पीडा अभवत्। अतः ते अनन्तरं तद्दिने सर्वे किं, सर्वे शशकाः मिलित्वा एकं मन्त्रालोचनं कुर्वन्ति, मीटिङ्ग् कुर्वन्ति, सर्वे सम्भूय चिन्तयन्ति एतेषां गजानां निवारणाय अस्माभिः किं करणीयं, कथञ्चित् निवारणीयम् इति। शशकः तु अत्यन्तं चतुरः अस्ति, पूर्वं वयं कथायां दृष्टवन्तः भासुरक विषये एवम्। अतः गजस्य, गजानाम् आगमनं निरोद्धव्यं, निवारणीयं, तदर्थं ते उपायं चिन्तयन्ति। तदर्थम् उपायं, इम्प्लिमेण्टेशन् इति वदामः खलु, कार्यान्वयनं करणीयं। किं कुर्वन्ति, लम्ब, तत्र बहवः शशकाः सन्ति, लम्बकर्णः इति कस्यचित् शशकस्य नाम, तं ते अपायिण्ट् कुर्वन्ति, अपायिण्ट् कुर्वन्ति, नियोजयन्ति, किमर्थं, गजानाम् आगमनं निरोद्धुं कश्चन उपायः चिन्तनीयः इति ते चिन्तयन्ति। पूर्वमपि सः एव स्वबुद्धिकौशलेन सिंहं मारितवान् आसीत्, तस्य नाम लम्बकर्णः इति, इदानीं तत्र नाम वदन्ति, पूर्वं कदाचित् तत्र नाम न आगतं लम्बकर्णः इति। स अनन्तरदिने किम् अभवत्, गजानाम् आगमनमार्गे सः लम्बकर्णः नाम शशकः तिष्ठति, गजगणस्य नायकः यः अस्ति चतुर्दन्तः इति, सः आगच्छति। तदा लम्बकर्णः वदति, किमर्थम् अत्र आगच्छति दुष्टगज, अत्र एषः जलाशयः
भगवतः चन्द्रस्य जलाशयः अस्ति, अत्र भवता नागन्तव्यम् इति वदति। तदा गजनायकः पृच्छति, भवान् कः? अहमेव शशकः अस्मि, लम्बकर्णः, अत्र चन्द्रमण्डले अहं निवसामि, एतस्य सर्वं तस्य उपायः। चन्द्रः मां दूतरूपेण अत्र भवत् समीपे प्रेषितवान्, एवं चन्द्रसन्देशं स्वीकृत्य अहम् अत्र आगतवान्। अतः भवतः चन्द्रसन्देशम् एवं रीत्या अहं श्रावितवान् इति। भवताम् आगमनेन मम बान्धवानां पीडा भवति। बान्धवः इत्युक्ते अत्र ये वसन्ति जलाशये, चन्द्रस्य जलाशयः, तत्र ये वसन्ति ते सर्वे चन्द्रस्य बान्धवाः, अतः भवद्भिः अत्र न आगन्तव्यम् इति उक्तवान् इति स वदति। यदि आगच्छन्ति तर्हि दण्डयामि। एवं चन्द्रस्य नाम श्रुत्वा चतुर्दन्तः भीतः अभवत्। यः गजानां नायकः आसीत्, गजयूतः आसीत्, समूहस्य गणस्य नायकः, सः पृच्छति, भीत्या पृच्छति, तर्हि इदानीं चन्द्रः कुत्र अस्ति इति। तदा शशकः वदति, एतत् सर्वं शशकस्य उपायः। ह्यः भवतां, ह्यः भवन्तः आगतवन्तः खलु, पादाघातेन बहवः शशकाः व्रणिताः, तेषां व्रणः अभवत्, बहु कष्टम् अभवत्, अतः तेषां समाश्वासनं करणीयं, सान्त्वनं करणीयम्, अतः आगतः अत्रैव जलाशये अस्ति, आगच्छतु दर्शयामि इति सः वदति। कः वदति? शशकः चतुर्दन्तं गजं वदति। ततः गजः जलाशयसमीपं गच्छति, शशकेन सह गच्छति। रात्रिः आसीत्, जलमध्ये चन्द्रप्रतिबिम्बं दृश्यते स्म। पूर्वतनकथायामपि कूपे जले सिंहस्य प्रतिबिम्बं दृष्ट्वा सः आक्रमणं कृत्वा मृतः सिंहः। अत्र इदानीं रात्रिसमयः, अतः चन्द्रः अस्ति, जलमध्ये चन्द्रप्रतिबिम्बम् आसीत्, तद् प्रदर्श्य शशकः वदति, पश्यतु इदानीं सः ध्यानमग्नः अस्ति, यदि ध्यानात् उत्तिष्ठति तर्हि भवन्तम् अवश्यं दण्डयिष्यति, शीघ्रमेव इतः गच्छतु इति सः वदति। एवं चन्द्रात् भीतः चतुर्दन्तः स्वगणैः सह ततः धावितवान्, पुनः कदापि तत्र नागतः। एवं लम्बकर्णः स्वबुद्ध्या तत्र पूर्वतनकथायां सिंहस्य मारणं कारितवान्, अत्र शशकानां प्राणरक्षणं कुर्वन् चिरकालम् आसीत् इति चतुरः शशकः इत्यस्याः कथायाः सारांशः। इदानीं वयम् अग्रे गच्छामः। दुष्टैः सह वासः इति अग्रिमा कथा अस्ति। वयं कथां स्मरामः, दुष्टैः सह वासः करणीयः वा नाम दुष्टैः सह वासः कृतः चेत् सर्वदा दुष्टाः दुष्टाः एव, ते कदापि सज्जनाः न भविष्यन्ति, तेषां सौजन्यं न भविष्यति। अतः दुष्टैः सह वाससमये अत्यन्तं जागरूकता निर्वाहय, अथवा तैः सह वासः न कर्तव्यः इति अस्याः कथायाः नीतिः। एकस्मिन् वने मदोत्कटः नाम सिंहः वसति स्म। पूर्वतनकथायां सिंहः आसीत्, तत्रापि सः भासुरकः, चतुरः शशकः इति कथायाम्। अत्रापि कश्चन सिंहः अस्ति, स एव दुष्टः, तस्य नाम मदोत्कटः इति। तस्य केचन अनुचराः आसन्, सेवकाः, अनुचरन्ति इति अनुचराः, गजः, काकः, शृगालः इति तस्य अनुचराः, सिंहस्य अनुचराः। कदाचित् किं भवति, क्रथनकः नाम उष्ट्रः तद्वनम् आगच्छति। तं दृष्ट्वा सिंहस्य अनुचराः, काकः, गजः, शृगालः सर्वे वदन्ति, तम् उष्ट्रं भवान् मारयतु इति। ते सर्वे अनुचराः नायकं सिंहं वदन्ति, तस्य मांसं खादामः, भवान् तं मारयतु इति। तदा सिंहः वदति, तथा न करणीयं, सः अस्माकं वनम् आगतः अस्ति, सः अस्माकम् अतिथिः, इदानीं गृहम् आगतं जनं किं वयं पीडयामः वा, तथा न मारणीयं, सः अस्माकम् अतिथिः अस्ति, गेस्ट् अस्ति, अतः न मारणीयः, तथा न करणीयम् इति वदति। अनन्तरं सिंहः उष्ट्रं समीपम् आहूय सः वदति, कुतः आगतः इत्यादिकं पृच्छति। अहं समीपग्रामात् आगतः इति उष्ट्रः वदति। एवं तर्हि भवान् पुनः ग्रामम् आगच्छतु, मा गच्छतु इत्युक्ते न गच्छतु, अत्रैव निर्भयं वसतु, भीतिः मास्तु तव इति सः वदति। कः वदति? सिंहः, मदोत्कटः नाम सिंहः वदति। एवं क्रथनकः उष्ट्रः तथैव तैः सह वसति स्म। कैः सह वसति स्म? काकः, गजः, शृगालः, सिंहः, एतैः सह क्रथनकः वसति।
एकस्मिन् दिने सिंहस्य किम् अभवत्? वस्तुतः सिंहः स्वयं मृगयां करोति, यत् यः आहारः अपेक्षितः कञ्चित् प्राणिनं गृहीत्वा सः खादति। एकस्मिन् दिने सिंहस्य अनारोग्यम् अभवत्, तस्य आरोग्यं सम्यक् नास्ति, सः निश्शक्य चलितुमपि न शक्नोति, उत्थातुं न शक्नोति, अतः तस्य आहारः नास्ति। अतः अनुचरान् काकं गजं शृगालं च आहूय वदति, कमपि मृगम् आनयन्तु, वयं खादामः इति सिंहः वदति। किन्तु अनुचराः गत्वा दृष्टवन्तः, कोऽपि मृगः तस्मिन् दिने कोऽपि प्राणी न लब्धः। तदा ते चिन्तयन्ति, के चिन्तयन्ति? शृगालः, काकः, गजः, एते सर्वे त्रयः अनुचराः चिन्तयन्ति, अस्माकं नायकस्य सिंहस्य आहारः नास्ति, अतः अद्य अयम् उष्ट्रः एव मारणीयः। अनन्तरं शृगालस्य समीपं शृगालः सिंहस्य समीपं आगतवान्। शृगालः वदति, किं वदति? कोऽपि मृगः न लब्धः, अतः वयं कृतनकमेव मारयामः। आरम्भे एव उक्तवान् आसीत् सिंहः अस्माकम् अतिथिः अस्ति, सः न मारणीयः। किन्तु इदानीं सिंहः अस्वस्थः अस्ति, अनारोग्यपीडितः अस्ति, अद्य तस्य भोजनं नास्ति, अतः कः मृगः? कोऽपि मृगः न लब्धः, एते अनुचराः अन्विष्टवन्तः। तदा एषः गत्वा एवं वदति, तदा सिंहः क्रोधेन वदति, मूर्ख, एवं न वदतु, यतः अहं तस्मै अभयं दत्तवान् अस्मि, निर्भयेन अस्मिन् अरण्ये अस्माभिः सह भवान् वसतु इति मया अभयं दत्तमस्ति, वचनं दत्तमस्ति, प्रामिस् कृतमस्ति, अतः एवं न करणीयं, सः न मारणीयः। अनन्तरं शृगालः अभयं सः वदति, अभयं दत्त्वा मारणं चेत् दोषः, सः भवन्तं न मारयिष्यामः, अत्रैव तिष्ठतु, निर्भयं तिष्ठतु इति उक्त्वा मारितं चेत् दोषः। इदानीम् अतः मारणं सः दोषः, परन्तु सः स्वयमेव स्वामिकार्यार्थं, मम स्वामी अस्ति अयं सिंहः इति मत्वा आत्मार्पणं करोति, आत्मनः बलिदानं करोति, तर्हि मारणे दोषः नास्ति इति शृगालः वदति। अनन्तरं सिंहः, तर्हि यथा रोचते अस्तु, तर्हि एवं भवितुमर्हति इति एवं चिन्तयन्ति। तदर्थं ते कञ्चित् उपायं चिन्तयन्ति, वयम् अग्रे कथां जानीमः। एकैकः अपि गत्वा सिंहस्य समीपे वदति, अद्य कोऽपि मृगः न लब्धः, अतः भवान् कृपया, एषः कश्चन उपायः तेषां त्रयाणामपि, काकस्य, गजस्य, शृगालस्य च, यदि वयम् एवं वदामः, अन्ते कृतनकः अपि एवं वदिष्यति इति विचिन्त्य, ते एकैकः, तेषु एकैकः अपि गत्वा, अद्य भवान् मां खादतु, मां खादित्वा प्राणरक्षणं करोतु, तेन मम स्वर्गप्राप्तिः भवति, आत्मार्पणं करोमि खलु नायकस्य निमित्तम् इति काकः वदति, शृगालः वदति, गजः अपि वदति। एवं आरम्भे काकः वदति, अनन्तरं शृगालः वदति। काकः शरीरेण लघु भवति, शृगालः किञ्चित् इतोपि बृहदाकार शरीरः, अनन्तरं गजः, सः तु इतोपि बृहदाकार। अतः काकस्य कथनानन्तरं शृगालः वदति, भवतः शरीरे स्वल्पमेव मांसमस्ति, अधिकं नास्ति, तद् महाराजस्य सिंहस्य पर्याप्तं न भवति, अतः सः मां खादतु इति सः वदति। अनन्तरं गजः वदति एतं प्रति, शृगालं प्रति, भवतः शरीरमपि अल्पमेव, अतः मां खादतु सः इति वदन्ति। ते त्रयः अपि वदन्ति, एतेन मम स्वर्गप्राप्तिः भवतु, मम प्राणार्पणं भवतु इति। एतत् सर्वं श्रुत्वा क्रथनकः चिन्तयति, सर्वेपि मां खादन्तु, मां खादतु, मां खादतु इति सिंहम् उक्तवन्तः, परन्तु सिंहः कमपि न खादितवान् एव, अतः अहमपि तथैव विज्ञापनं करोमि, सिंहः मां न खादिष्यति, यतः सिंहः अन्यं न खादितवान् खलु, मामपि न खादिष्यति इति सः विचिन्त्य किं करोति, सिंहं प्रति वदति, प्रभो, गजस्य मांसं खादितुं कष्टं भवति, अतः मां खादतु, मम स्वर्गप्राप्तिः भवतु इति। एषः एव उपायः आसीत् त्रयाणामपि, सः तथा वदतु इति अपेक्षा आसीत्। यदा कृपणकस्य वाक्यं समाप्तं यावत् तावदनुक्षणं ते सर्वे अनुचराः तस्य उपरि आक्रमणं कृत्वा तं हत्वा मारयित्वा सन्तोषेण तस्य मांसं खादितवन्तः। अत एव अस्याः कथायाः शीर्षकमस्ति दुष्टैः सह वासः। एतैः दुष्टैः सह वासः कृतः इत्यतः उष्ट्रेण का गतिः प्राप्ता
सः मृतः अभवत् अतः दुष्टैः सह वासः न करणीयः इति अत एव उच्यते इति अस्याः दुष्टाः सर्वदा दुष्टाः एव ते सौजन्यं दर्शयन्तः एव अन्ते दौष्ट्यं दर्शितवन्तः इति अत्र तात्पर्यम् अष्टमी कथा अस्ति सत्यात् नास्ति परो धर्मः इति तां कथाम् इदानीं वयं पुनः स्मरामः तां कथामपि वयं स्मरामः पूर्वं सत्यव्रतः नाम महाराजः आसीत् सा स्वस्य जीवनलक्ष्यं सर्वेषामपि जीवनस्य किञ्चन लक्ष्यं भवति सः जीवनधर्मम् अथवा कर्तव्यं लक्ष्यं किं चिन्तयति स्म सत्यमेव मम जीवनलक्ष्यम् इति सः आचरति स्म अतः सः सत्यव्रतः नाम सर्वेषाम् आदर्शः आसीत् व्यराजत तथा आसीत् सदा सत्यमेव पालयति स्म एकस्मिन् दिने किम् अभवत् सः ब्राह्मी मुहूर्ते उत्थाय स्नानार्थं गच्छन् आसीत् तदा काचित् सुन्दरी गच्छन्ती अस्ति बहिर्गच्छन्ती अस्ति तां दृष्ट्वा सः पृच्छति का त्वं कुत किमर्थं गच्छति राजभवनात् इति पृच्छति वयमत्र स्मरामः लक्ष्मीः त्यागः अनन्तरं सदाचारः कीर्तिः एवं चत्वारः निर्गच्छन्ति अन्ते सत्यनामकः आगच्छति कथां वयं स्मरामः एवम् आरम्भे धनलक्ष्मी अस्मि अहं चिरात् बहु चिरात् इत्युक्ते बहुकालतः चिरम् इत्युक्ते बहुकालम् इत्यर्थः यतः चिरञ्जीवी इति वयं पठामः चिरं जीवति इति चिरञ्जीवी चिरात् बहोः कालात् तव भवने अहं निवासं कुर्वती आसम् इदानीं गन्तुम् इच्छामि अतः अनुमतिं ददातु इति वदति अस्तु साधु गच्छतु भवति पुनर्दर्शनाय पुनर्मिलामः इति सः वदति एवम् अनन्तरक्षणे एव पुनः सत्यव्रतः अम्बरम् एकं पुरुषं पश्यति एवं यदा स्नानार्थं गच्छन् आसीत् आरम्भे एका महिला गच्छन्ती दृष्टा तां पृष्टवान् लक्ष्मीः इति अवदतु अहं गन्तुम् इच्छामि अस्तु गम्यताम् इति उक्तवान् अनन्तरक्षणे सः पुनः एकं पुरुषं पश्यति कः त्वं किमर्थं भवनं त्यक्त्वा गच्छति इति पृच्छति तदा सः वदति अहं त्यागः अस्मि धनमेव नास्ति चेत् धने निष्क्रान्ते त्यागस्य कथं योगः इति सः पृच्छति धनं नास्ति चेत् त्यागस्य उपस्थित्या किं प्रयोजनम् अतः अहमपि गन्तुं सङ्कल्पं कृतवान् निश्चितवान् ममापि अनुमतिं ददातु इति अस्तु इति तस्मै अपि अनुमतिं ददाति पुनरपि महाराजः तस्मै अनुमतिं दत्तवान् समनन्तरं पुनः कश्चन पुरुषः निर्गच्छन् राज्ञा दृश्यते अथवा महाराजः पश्यति तदा तं पृच्छति आश्चर्य मग्नः राजा पृच्छति कः भवान् किमर्थम् एवं गन्तुं प्रवृत्तः इति सः वदति अहं सदाचारः एवम् आदौ लक्ष्मीः अनन्तरं त्यागः इदानीं तृतीयः सदाचारः यत्र नास्ति धनं यत्र नास्ति त्यागः तत्र सदाचारेण कथं वर्तेत इति कथम् अहं स्थातुं शक्नोमि अतः अहमपि निर्गन्तुम् इच्छामि इति सः अवदत् एवं लक्ष्मीः त्यागः सदाचारः त्रयः गताः तदनन्तरं द्वित्राः क्षणाः अतीताः तदा काचित् सुन्दरी गच्छन्ती दृष्टा पुनः महाराजः पृच्छति का त्वं किमर्थं गच्छति सा वदति अहं कीर्तिः अस्मि स्त्री स्त्रीलिङ्गम् अस्ति पूर्वमपि कदाचित् मया उक्तं कीर्तिः मतिः गतिः प्रीतिः कृतिः एतत् सर्वं स्त्रीलिङ्ग कीर्तिः अस्मि भवान् तु त्यक्तधनत्यागसदाचारः इत्युक्ते धनं त्यक्तवान् त्यागं त्यक्तवान् सदाचारं सर्वान् प्रेषितवान् अतः अहम् एकाकिनी अत्र किमर्थं मम उपस्थित्या किं प्रयोजनम् अहं किमर्थं निवसामि अहमपि निर्गच्छामि इति उक्तवती तदा अस्तु इति सः अङ्गीकृतवान् कः अङ्गीकृतवान् सत्यव्रतः तदनन्तरं पुनः कश्चन एवं चत्वारः निर्गताः ततः दिव्यपुरुषः पुनः कश्चन तत्र गच्छन् दृष्टः तदा सः राजा पृच्छति कः भवान् किमर्थं गच्छति इति तदा सः वदति वस्तुतः किमस्ति तत्र सत्यं धनं गतं त्यागः गतः सदाचारोऽपि नास्ति कीर्तिरपि निर्गता अतः सत्यनामकेन अहं किमर्थम् अत्र तिष्ठेयम् एकाकी भूत्वा कथं वासं कर्तुं शक्नोमि अतः अहमपि गमिष्यामि इति सः वदति कः वदति सत्यनामकः
तदा महाराजस्य किञ्चित् भीतिः, किं कर्तव्यतामूढः अभवत् सः। किमर्थं? तस्य जीवनधर्मः एव अस्ति सत्यं, जीवनलक्ष्यमस्ति सत्यं, सत्यं पालयन् सः सर्वेषाम् आदर्शः आसीत्। सः इदानीं क्षणं यावत् तस्य विभ्रान्तिः अभवत्, सः ससंभ्रमम्। संभ्रम इत्युक्ते कन्नडभाषायां सन्तोषः इति अर्थः, किन्तु संस्कृते संभ्रम इत्युक्ते किं कर्तव्यमिति न ज्ञायते, त्वरा गडिबिडि इति यद् वदामः, ससंभ्रमं सन्तोषः इति न अर्थः। एवं तस्य पुरुषस्य पादयोः पतित्वा, एवं न गच्छतु कृपया, अहं तुभ्यम् अनुमतिं न दास्यामि, त्वद् त्वां विना जीवितुमपि अहं न शक्नोमि, मास्तु धनं, त्यागः अपि मास्तु, सदाचारः कीर्तिः मास्तु, किन्तु त्वां विना, सत्येन विना मम जीवनं जीवितमेव निष्फलं भवेत्, अतः भवन्तम् अहं न त्यजामि, त्वां न जहामि, जहामि इत्युक्ते त्यजामि, कृपया त्वम् अत्रैव तिष्ठ इति सः प्रार्थयति। कः प्रार्थयति? सत्य सः नामकः राजा सत्यव्रतः। एवं यदा महाराजं प्रति प्रसन्नः सत्यनामकः किं करोति, पुनः सः भवनं प्रविशति, अस्तु इति सः न निर्गतः पुनः प्रविशति। अनुक्षणं ये गताः आसन्, लक्ष्मीः, यागः, सदाचारः, कीर्तिः, ते सर्वे सपदि, तन्नाम शीघ्रं कुत्र सत्य, कुत्र सत्यनामकः, कुत्र अस्ति इति पृच्छन्तः, ते सर्वे चत्वारः अपि राजभवनं पुनः प्रविष्टवन्तः। तदा महाराजः तस्य आश्चर्यं, कथं पुनः एवं भवतां प्रत्यागमनम् इति पृच्छति। तदा धनलक्ष्मीः वदति, सत्यमनुसृत्येव वयं तिष्ठामः, सत्यं यत्र तिष्ठति तत्र वयं भवामः, अतः तस्य आश्रयं स्वीकृत्य धनलक्ष्मी राराजते, अतः सत्यं यत्र अस्ति तत्र लक्ष्मीः भवति इति। एवं सत्यस्य तस्य कथनं किञ्चित् भवति। एवम् अनन्तरं त्यागः अपि वदति, सत्यरहितस्य त्यागस्य सार्थकता नास्ति, यत्र सत्यमस्ति तत्र त्यागेन भवितव्यमिति, सत्येन विना त्यागेन किं प्रयोजनम् इति सः सत्यं वदति, त्यागः वदति। तदनन्तरं किं कीर्तिः अपि वदति, सदाचारः वदति, सत्येन विना सदाचारः न भवति, अपि तु किं भवति, दुराचारः, दुष्टः आचारः इति भवति, अतः मामपि अनुगृह्णातु इत्युक्ते पुनः प्रवेष्टुम् अनुमन्यताम् इति। पुनरपि कीर्तिः आगत्य मामपि क्षमस्व, एवं यथा भवनस्य स्तम्भः भवन्ति, पिल्लर्स् इति वदामः, तथा कीर्तिभवनस्य, कीर्तिनामकभवनस्य चत्वारः स्तम्भाः भवन्ति। के चत्वारः स्तम्भाः इत्युक्ते धनं, त्यागः, सत्यं, सदाचाराः इति। अतः तान् स्तम्भान् विमुच्य कीर्तिभवनं न तिष्ठति, पतिष्यति, अतः कीर्तिभवनं कुत्रापि प्रतिष्ठितं न भवति। कीर्तिः तिष्ठेत् चेत् धनं, त्यागः, सत्यं, सदाचार, एते सर्वे भवेयुः इति कीर्ति वदति, अतः प्रसन्नः भवति। एवं सत्यव्रतमहाराजः सर्वेभ्यः तत्र सम्मतिं दत्त्वा, अनुमतिं दत्त्वा, अत्यन्तं सन्तुष्टः अभवत् इति इयं कथा। अतः अस्माभिः अपि ज्ञातव्यं, सत्यम् अनुष्ठीयेत चेत्, अनुष्ठीयते चेत् धनत्यागसदाचारकीर्तयः सार्थकाः भवन्ति, अर्थपूर्णाः भवन्ति, सार्थकाः भवन्ति। अत एव सत्यान्नास्ति परो धर्मः इति अत्र सत्यस्य वैशिष्ट्यं प्रदर्शितम् अस्यां कथायाम्। अत एव सत्यान्नास्ति परः धर्मः, परः इत्युक्ते श्रेष्ठः, श्रेष्ठं कर्तव्यम् इति तत्र तात्पर्यम्। अग्रिमा कथा अस्ति नवमी कथा, दृष्टिभेदः इति। सद्यः एव गतसप्ताहे प्रायः वयं पठितवन्तः दृष्टिभेद वा प्रगतसप्ताहे। अत्र भवति किम् अष्टावक्रस्य कथा वयं पठितवन्तः। जनकस्य आस्थानमस्ति महाराजः जनकः, वयं जानीमः, पण्डितसभां कृतवान्। तस्यां सभायां बहवः पण्डिताः समागताः आसन्, वादप्रतिवादादिकं प्रचलति स्म। इदानीमपि समाजे एवं चर्चाः भवन्ति, शास्त्रगोष्ठी इति, विद्वद्गोष्ठी इति कथ्यते, बहुत्र प्रायः मठेषु, बहुषु स्थानेषु एतद् आयोजयन्ति, स्वस्य ज्ञानकौशलं, ज्ञान जिज्ञासूनां
तत्र श्रवणमपि भवति, श्रोतुमपि केचन आगच्छन्ति, वादं मण्डयितुमपि आगच्छन्ति। एवं वादप्रतिवादकुशलाः बहवः तत्र आसन्। तदा सः वादः कथमासीत्, किञ्चित् स्टाण्डर्ड् इति वदामः खलु, उच्चस्तरीयः आसीत्। अतः सामान्यपण्डितस्य वा सामान्य मनुष्याणां जनानां तत्र प्रवेशः न भवति स्म, न आसीत्, तेषाम् अर्थः अपि कदाचित् न भवेत्। एवं तादृशीं सभां प्रवेष्टुम् अष्टावक्रः प्रयत्नं करोति, अष्टावक्रः तत्र आगतः इत्यर्थः। वस्तुतः अष्टावक्रः वस्तुतः महान् पण्डितः, किन्तु तत्र ये सम्मिलिताः सन्ति ते न जानन्ति अष्टावक्रस्य सामर्थ्यं पाण्डित्यं च। किन्तु अष्टावक्राय कः अवकाशं तत्र अवसरं प्रयच्छति ददाति, तस्मै तत्र कोऽपि प्रशंसकः अपि नासीत्। अग्रे वयं कथां जानीमः, तस्य शरीरम् अत्यन्तं विरूपं दृश्यते अष्टावक्रस्य, तादृशस्य तं दृष्ट्वा कश्चन भिक्षुकः वा इति एवं जनाः चिन्तयन्ति, तस्य विरूपं चर्मणः स्वरूपम् इत्यादिकं दृष्ट्वा। अतः कोऽपि तम् अन्तः गच्छतु इति वा अथवा साहाय्यकर्ता वा कोऽपि तस्य नासीत्। सः चिन्तयति स्म भगवान् एक एव एकैकसहाय इति, तस्य विश्वासः। सः किं करोति अग्रे पश्यामः। अष्टावक्रः किं करोति, यद् सर्वं बहु विशेषः नास्ति, कथायाः सारांशमात्रं पश्यामः। एवम् अन्तः शास्त्रगोष्ठी चलति, नाम पण्डितानां सभा चलति जनकस्य आस्थाने। त्रीणि दिनानि यावत् सः जनकस्य सभाभवनस्य द्वारे एव प्रतीक्षां करोति, मम अद्य अवसरः प्राप्येत, अद्य अवकाशं दद्युः, अद्य माम् अन्तः आह्वयन्ति इति आशया सः प्रतिदिनं प्रतीक्षां करोति। त्रीणि दिनानि, एकं दिनं न दिनद्वयं न दिनत्रयं प्रतीक्षां करोति। पण्डिताः सर्वे पश्यन्तः अपि न पश्यन्ति वा, एवम् अन्तः गच्छन्ति आगच्छन्ति। एवम् एतादृश अवकाशः लब्धश्चेत् लभ्यते इति सः निरीक्षां कुर्वन्नेव आसीत्, तस्य प्रयत्नं सः न त्यक्तवान्। एतस् कश्चन पण्डितः, एवं बहवः पण्डिताः आसन्, तेषु एकः एतस्य अष्टावक्रस्य महतीम् इच्छां ज्ञात्वा महाराजं निवेदयति। एवं तत्र वयसा वृद्धः अपि नास्ति, तादृशः कश्चन तत्र मध्यवयस्कः इव दृश्यते, अनुभवरहितः इव दृश्यते। एवं तत्र द्वारे अस्ति, सः द्वारे अस्ति इति सः एवं राजानं निवेदयति। एतत् सर्वं श्रुत्वा राजा चिन्तयति, प्रायः अत्र एकं पदमासीत्, अहेः पदगतिम् अहिरेव जानाति इति, अहे इत्युक्ते सर्पः इत्युक्तमासीत्। अतः एवं कश्चन महात्मा एव स्यात्, सः महान् पण्डितः स्यात्, वयं न जानीमः इति मत्वा महाराजः तस्य अन्तः आगमनाय अनुमतिं ददाति अथवा आज्ञापयति, अन्ये तम् अन्तः आनयन्ति। तदा यदा तदनन्तरं यदा महाराजस्य आज्ञा भवति अथवा अनुमतिः भवति, अष्टावक्रः सभां प्रविशति। तदा संवादः, पण्डितानां वादविवादः अत्यन्तं सीरियस् रूपेण गम्भीररूपेण प्रचलति स्म। यदा एवम् अष्टावक्रः अन्तः प्रवेशं कृतवान् तदा सर्वेषां दृष्टिः तत्र गता, सर्वे तं दृष्टवन्तः। महाराजं विहाय अथवा महाराजं विना अन्य सर्वेपि पण्डिताः तं दृष्ट्वा उच्चैः हसन्ति। किमर्थं हसन्ति, सः अत्यन्तं दर्शनेन एवं विरूपः अस्ति, भिक्षुकः इव तथा अस्ति, अयं कोवा पण्डितः इति ते उच्चैः हसन्ति। किन्तु महाराजः न हसति, महाराजः एतत् सर्वं परिशीलयन्नेव आसीत्। अष्टावक्रः किं करोति तदा, यदा सर्वे पण्डिताः हसितवन्तः, अष्टावक्रः इतोपि उच्चैः हसति, पण्डितान् अतिक्रमे इत्युक्ते पण्डितानाम् अपेक्षया इतोपि अधिकम् उच्चैः सः हसितवान्। तदा पण्डिताः सर्वे दिग्भ्रान्ताः, किमर्थम् अयं हसति, वयं तु एतस्य अत्र अस्ति, एतस्य विरूपं शरीरस्य विरूपं दृष्ट्वा वयं हसितवन्तः, एषः किमर्थं हसति इति तेषां सन्देहः अभवत् तेषां पण्डितानां। तदा तत्र तेषु पण्डितेषु कश्चन पृच्छति, अष्टावक्रमेव साक्षात् पृच्छति सः, किमर्थं हसति भवान् इति। तदा अष्टावक्रः वदति,
अत्र अस्यां सभायां महान्तः पण्डिताः सन्ति इति श्रुत्वा अहं महाप्रयत्नेन त्रीणि दिनानि यावत् अत्र प्रतीक्षां कृत्वा अत्र आगतः। किन्तु अत्र आगत्य पश्यामि पण्डिताः एव न दृश्यन्ते इति वाक्यम् अत्र नास्ति वस्तुतः। तम ते सर्वे पण्डिताः न इव सः तादृशवाक्यानि वदति। आगत्य भवादृशान् दृष्टवान् खलु, अत्र पण्डितां न दृष्टवान्। अत्र न खलु पाण्डित्यपुष्टाः, केवलं के सन्ति अत्र, चर्मकाराः एव समाविष्टाः। समाविष्टाः इत्युक्ते सम्मिलिताः सन्ति। पण्डितसभायां पण्डिताः भवेयुः खलु, चर्मकाराः कथम् इति ज्ञात्वा इति विचिन्त्य अहमुच्चैः हसितवान् इति अष्टावक्रः अवदत्। तस्य वचनं श्रुत्वा पण्डिताः अत्यन्तं क्रुद्धाः, तेषां कोपः। वयं तु एतावत् पण्डिताः स्मः, अस्मासु एतावत् पाण्डित्यमस्ति, महत् पाण्डित्यमस्ति, किं वयं चर्मकाराः, पादरक्षानिर्माणकर्मकराः वा? चर्मकाराः न इत्युक्ते तथा। तत् पदश्रवणेन ते अत्यन्तं रुष्टाः अभवन्, क्रुद्धाः, कुपिताः। तदा तेषां स्थितिं दृष्ट्वा अष्टावक्रः वदति, भवतां कृते यत् पदं, पदम् इत्युक्ते शब्दः, वर्ड्, समुचितम्, उचितमस्ति, योग्यमस्ति, तदेव मया प्रयुक्तं, मया सः प्रयोगः कृतः। कः प्रयोगः? चर्मकाराः इति प्रयोगं कृतवान् खलु। भवतां प्रवृत्तेः, भवद्भिः मां दृष्ट्वा यद् हसितं, तस्य प्रवृत्तेः योग्यं पदं मया प्रयुक्तम्, अतः चर्मकाराः एव चर्ममर्म जानन्ति इति सः एवम् अन्येन, भवन्तः सर्वे, सः किञ्चित् विवरणं करोति, मम चर्म दृष्ट्वा, मम चर्म परिशील्य हसितवन्तः खलु, अतः अवश्यं भवन्तः चर्मकाराः एव, चर्मवासनायुक्ताः। मम पाण्डित्यं परिशीलयितुं प्रयत्नः अपि भवद्भिः न कृतः। कदाचित् इदानीम् एवं भवति अस्माकं समाजे अपि, बाह्यसौन्दर्यं दृष्ट्वा वयं तत्र ओ एषः उत्तमः स्यात् इति, न, अन्तः सः सद्गुणी, गुणवान् अस्ति वा इति द्रष्टव्यं भवति। अन्तरङ्गं सः सत्यवान् अस्ति वा, गुणवान् अस्ति वा, शीलवान् इत्यादिकम्। किन्तु मम बाह्यरूपं दृष्ट्वा भवद्भिः हसितं, मम पाण्डित्यं कीदृशम् अस्ति इति परिशीलने यत्नोऽपि न कृतः। अतः वास्तविकतया पण्डिताः चेत् ते कथं भवन्ति? अन्तर्दृष्टिमण्डिताः भवन्ति। अन्तः सस्य पाण्डित्यम् अस्ति वा? पण्डिताः इत्युक्ते अलङ्कृताः। बहिर्दृष्टिरताः केवलं ते नाममात्रेण पाण्डिताः एवं भवन्ति। अतः एवम् इति उक्तवान्। तदनन्तरम् अत्र कश्चन भागः समाप्तः। तदा जनकः, महाराज एतत् सर्वं परिशीलयन्नेव आसीत्, पश्यन्नेव आसीत्, अस्तु ऋषिवर्य, तव पाण्डित्यं त्वं दर्शय इति वदति। तदा अष्टावक्रः स्वस्य प्रतिभां दर्शयति, पश्यति इति पशुः, पशूनां बाह्यदृष्टिरेव भवति, मननान्ति मानव, सः बहु जानाति, तस्य बहु पाण्डित्यमस्ति, कस्य, अष्टावक्रस्य। अतः मानवाः अन्तर्दृष्टिविशिष्टाः भवन्ति इति स्वस्य उपन्यासं सः करोति। एतद् वयं सर्वे पठितवन्तः। अतः पण्डितैः किं करणीयम्? अन्तर्दृष्टिम् अभिवृद्ध्य अन्तर्भावान्, प्रशान्तमनोहरान् कर्तुमेव पण्डितैः प्रयतनीयम् इति सः पण्डितानां कार्यं किं, वैशिष्ट्यं किं, तैः कथं चिन्तनीयं, तदा एव ते पण्डिताः भविष्यन्ति इत्यादि सः तत्र निरूपयति। एतत् सर्वं श्रुत्वा तत्र ये मिलितवन्तः, ये सम्मिलिताः आसन् पण्डिताः, ते सर्वे तस्य उपदेशं श्रुत्वा विस्मयचकिताः अथवा विस्मयाविष्टाः, नाम आश्चर्यम् अनुभूतवन्तः इत्यर्थः। तस्य सामर्थ्यं ज्ञात्वा प्रशंसामपि कृतवन्तः। आदौ केवलं तस्य शरीरस्य विरूपं दृष्ट्वा ये पण्डिताः हसितवन्तः आसन्, ते एव इदानीं तस्य उपदेशं श्रुत्वा सामर्थ्यं ज्ञात्वा प्रशंसामपि कृतवन्तः इति अग्रिम कथां गच्छामः। ध्रुवचरितम् इति गतसप्ताहे एव इयं कथा पठिता। तत्र उत्तानपाद महाराजस्य कथा भवति। उत्तानपादस्य पत्नीद्वयमासीत्, सुनीतिः, सुरुचिः, सुनीतिः च। सुरुच्याः पुत्रः उत्तमः, सुनीत्याः पुत्रः ध्रुवः,
कदाचित् उत्तमः सुरुचिः राज्ञः अत्यन्तं प्रियतमः आसीत्। तस्याः पुत्रः उत्तमः अपि अत्यन्तं प्रियपात्रम् आसीत् तस्य। कदाचित् किं सुनीते या अस्ति, उत्तानपादस्य महाराजस्य द्वे पत्न्यौ, सुनीतिः सुरुचिः। सुरुच्याः पुत्रः उत्तमः, सुनीतेः तनयः ध्रुवः। कदाचित् उत्तमः पितुः अङ्के उपविष्टवान् आसीत्। एतद् दृष्ट्वा अहमपि अद्य उपविशामि इति ध्रुवः सुनीत्याः पुत्रः ध्रुवः इच्छति। परन्तु तत्र भूपतिः महाराजः तत्र तावद् आसक्तिं न दर्शयति। एतत् सर्वं पश्यन्ती आसीत् सुरुचिः। सापि तं सन्दर्भं सा यदा पितुः अङ्के उपवेष्टुम् इष्टवान् तदा सा तं तर्जयति। कं तर्जयति? ध्रुवं। पितुः अङ्कम् आरोढुं यत् धैर्यं भवतः, अतः त्वया न आरोढव्यम् इति तत्र तात्पर्यं। वृथा प्रयत्नः मास्तु, यत् अस्य राज्यस्य शासनं राजासनम् एतत् सर्वं मम पुत्रस्यैव उत्तमस्यैव योग्यमस्ति, तव न इति सा तं तर्जयति। अपि च सुनीत्याः आत्मनः जन्म एवम् इति तं निन्दति सा। एतादृशं स तु बालः अस्ति ध्रुवः, एतादृशं निन्दावचनं कटुवचनानि श्रुत्वा, सुरुच्याः कटुवचनानि श्रुत्वा सः ध्रुवः रोदनं कुर्वन् मातुः समीपं गच्छति। तत्र प्रवृत्तं सर्वं निवेदयति। तदा सुनीतिः माता दीना सति एवं वदति, इदानीम् उद्वेगं न करोतु, दुःखं मास्तु, भवता पुरा कृतं यत् कर्म अस्ति, पुण्यकार्यमस्ति, तत्तु कोऽपि अपहर्तुं न शक्नोति। अतः राजासनम् इत्यादि यद् उत्तमम् अस्ति तत्सर्वं यैः पुण्यं सम्पादितं तैः एव प्राप्यते इति मत्वा एतत् क्षमस्व इति, इत्युक्ते सुरुचिः यद् उक्तवती क्षमां करोतु, बहु चिन्तां न करोतु इति माता सुनीतिः पुत्रस्य ध्रुवस्य सान्त्वनं करोति। अतः उद्वेगं न करोतु, दुःखं न करोतु इत्यादि सा बालं सान्त्वयति। यदि सुरुच्याः वचनात् तव दुःखम् अभवत् तर्हि इदानीं किं करणीयम्? किमपि उत्तमकार्यं करोतु, पुण्यकार्यं करोतु, पुण्यस्य उपचयः नाम सङ्ग्रहः करणीयः, तदर्थं यत्नं करोतु, तेन सर्वाणि फलानि प्राप्यन्ते। अतैव सर्वफलप्रदे यत्नं कुरु इति अस्ति, फलानि प्राप्यन्ते। तादृशं पुण्यकार्यं क्रियतां, दुःखं मास्तु, सुशीलो भव इत्यादिकं सा माता पुत्रं बोधयति। तदा यदि पुण्यकार्यं क्रियते सम्पदः स्वयमेव अस्माकं समीपम् आगच्छन्ति। तदा ध्रुवः मातरं प्रति वदति, अम्बा इदानीं मम दुःखप्रशमनाय यद् उक्तं तत्तु मम हृदये न तिष्ठति इत्युक्त्वा सः एकम् अत्र अग्रे एकं श्लोकं वयं पठितवन्तः, सोऽहं तथा यतिष्ये यथा सर्वोत्तमोत्तमं स्थानं प्राप्स्यामि शेषाणां जगतामपि पूजितं, सुरुचिः दयिता राज्ञः तस्या जातोऽस्मिनोदरात् अम्बप्रभावं पश्य त्वं जातस्यापि तवोदरे इति सः वदति। तादृश उत्तमं स्थानम् अहं प्राप्स्यामि इति सुरुचिः दयिता अस्ति, राज्ञः उदरात् तस्याः राज्ञः दयिता सुरुचिः अस्ति, नोदरात् जातः अस्मि, तस्या उदरात् अहं जातः न, अतः अहं तव उदरे जातः, कीदृशं प्रभावम् इति त्वं पश्य इति सः वदति। अहम् उत्तमं स्थानं प्राप्तुं यतिष्ये, प्रयत्नं करिष्यामि इति सः अवदत्। अनन्तरं सः वदति पुनरपि उद्रेवरेभ्यः, उत्तमः अस्ति सः, यद्यपि तव उदरे न उत्पन्नः, इत्युक्ते मम साक्षात् भ्राता न, भ्राता एव, किन्तु पित्रा दत्तं राज्यस्य आसनं सः प्राप्नोतु, अन्यस्मै दत्तं स्थानं तु अहं न इच्छामि। किन्तु पिता अपि यत् उत्तमं स्थानं न प्राप्तवान्, तादृशं स्थानम् अहं प्राप्तुम् इच्छामि। अतः इति विचिन्त्य ध्रुवः किं करोति, मातरं नमस्कृत्य
मन्दिरात् राजमन्दिरात् निर्गत्य अरण्यं गच्छति सः सः अरण्ये एवं गच्छन् आसीत् तदा अभिमुखम् आगच्छन्ति सप्तऋषयः तान् प्रणम्य प्रवृत्तं सर्वं सः वृत्तान्तं निवेदयति नाम ते पृच्छन्ति तं कुत्र गच्छति इत्यादिकं तदा प्रवृत्तं वृत्तान्तं सः ध्रुवः निवेदयति सप्तऋषीन् पुनः एवं पृच्छति अहम् अर्थम् अर्थम् इत्युक्ते धनं वा राज्यं वैभवम् एतत् किमपि न इच्छामि परन्तु पुरा इतः पूर्वम् अन्येन यद् न भुक्तं यद् न अनुभूतं तादृशं विशिष्टं किञ्चित् इच्छामि अतः कृपया प्राप्ति उपायम् आवेदयन्तु इति ध्रुवः ऋषीन् प्रणम्य निवेदयति प्रार्थयति तदा ते ऋषयः सन्तुष्टाः तच्छ्रुत्वा तस्मै मन्त्रोपदेशं कुर्वन्ति मन्त्रोपदेशं कृत्वा विष्णोः आराधनं करोतु इति आज्ञाप्य ते ततः निर्गच्छन्ति के ऋषयः ततः निर्गच्छन्ति ध्रुवः अपि अत्यन्तं निष्ठया सः तत्र तपः करोति अरण्ये तपः करोति अत्र अस्ति हिरण्यगर्भपुरुषप्रधानाव्यक्तरूपिणे ओं नमो वासुदेवाय शुद्धज्ञानस्वरूपिणे इति एवं जपन् सः मधुवने तत्र घोरं तपः करोति तस्य कठोरतपसा भूकम्पः भवति मेदिनी तत्र सोढुम् अक्षमा भवति असमर्था भवति पर्वतैः सह तत्र चलनं भवति बहु कम्पनं भवति तदा देवाः अपि आकुलाः भवन्ति ते इन्द्रेण सह समालोचनं कृत्वा तस्य ध्यानभङ्गः करणीयः ध्रुवस्य इति ते चिन्तयन्ति मायाविनीं सुनीतिं सृष्ट्वा तत्र प्रेषयन्ति गत्वा मायाविनी सुनीतिः किं वदति एवं दारुणं कठोरं तपः न करोतु प्रत्यागच्छ निवर्तस्व अहं तु बहुभिः मनोरथैः त्वां प्राप्तवती अस्मि अतः दीनाम् एकां मम अनाथां न करोतु त्वां विना मम अन्या कापि गतिः नास्ति प्रत्यागच्छ इति सा निवेदनं करोति किन्तु तस्याः वचनं सः न शृणोति तदपि वदति सा यदि तपः न त्यजति अत्रैव प्राणान् त्यक्ष्यामि इति वदति सुनीतिः मायाविनी सुनीतिः किन्तु एवं यद्यपि प्रलपन्ती अस्ति सुनीतिः मायाविनी सुनीतिः सः अग्रे स्थितामपि न पश्यति एव ध्रुवः सः विष्णौ एव तदेकचित्तस्सन् सः ध्यानमग्नः अस्ति तदा तस्याः वचनानि न शृणोति पुनः पुनरपि तस्य ध्यानभङ्गाय प्रयत्नः करणीयः इति तेषां चिन्तनम् आसीत् खलु अतः राक्षसाः आगच्छन्ति राक्षसाः आयुधैः सह परन्तु एतेनापि ध्रुवः किञ्चिदपि न विचलितः किमपि कर्तुं ते न शक्तवन्तः एवम् एतत् सर्वे प्रयत्नाः कृताः तदा सुराः भीताः देवताः ते पुनः अपि श्रीहरिं शरणं गच्छन्ति ध्रुवः तपसः यथा निवर्तनं कुर्यात् तथा करोतु कृपया इति ते प्रार्थयन्ति तपः स्थगनी इति तदा श्रीहरिः सर्वान् उद्दिश्य वदति भवत्सु कस्यापि स्थानं ध्रुवः न इच्छति अतः भवतां भीतिः मास्तु इति तान् सर्वान् स्वधाम सम्प्रेष्य स्वस्वस्थानं गच्छन्तु भवन्तः इत्युक्त्वा ध्रुवस्य पुरतः सः प्रत्यक्षः भवति श्रीहरिः आविर्भूय प्रसन्नः अस्मि वरं वृणीष्व किं वरमिच्छति इति सः पृच्छति तदा भगवतः श्रीहरेः वचनं श्रुत्वा बालकः तस्य पादयोः प्रणम्य तस्य स्तुतिं बालकं क्षम्यतां ध्रुवः स्तोतुम् ऐच्छत् तस्य स्तवनं करणीयं स्तोत्रं वक्तव्यम् इति तदर्थम् इष्टवान् किन्तु सः यथा इच्छति तथा स्तोतुमपि अशक्तः अभवत् तस्य दर्शनात् पितरां सन्तुष्टः तदा स्तोतुमपि अशक्तः तदा हरिः किं करोति प्रेम्णा तस्य प्रीत्या तस्य स्पर्शं करोति तदा सः स्तोतुं शक्तः भवति ध्रुवः विविधस्तोत्रैः हरिं तोषयति समतोषयति तस्मात्
सन्तुष्टः हरिः अनन्तरं वरं वरया इति उक्तवान्। तदा सः यदर्थं तपः कृतमासीत् तत्सर्वं सः वदति। एवं सपत्नी मातुः भर्त्सनं तर्जनम् एतत् सर्वं श्रावयित्वा उत्तमोत्तमं व्ययरहितम् अव्ययं स्थानं प्रयच्छतु इति सः प्रार्थयति। अस्तु इति सः हरिः अङ्गीकरोति। गते जन्मनि मम आराधकः भक्तः एव आसीत् इत्यपि हरिः वदति। अनन्तरम् अस्मिन् जन्मनि राजपुत्रः जातः एवं सः तं वदति। इदानीम् उत्थानपादस्य पुत्रः अस्ति, यः मनः स्थिरीकृत्य मम आराधनं करोति, मम पूजां करोति, मम स्तवनं करोति, तस्य अभीष्टं निश्चयेन सिद्ध्यति, निश्चितम्। अतः मत् प्रसादात्, मम प्रसादात् इत्युक्ते अनुग्रहात्, त्वं सूर्य चन्द्र बुध कुज गुरु शुक्र शन्यादीनां ग्रहाणां सर्वनक्षत्राणां सप्तर्षीणां सुराणां च स्थानात् उपरि स्थानम् इत्युक्ते श्रेष्ठम्, उत्तमोत्तमम्, उत्तमोत्तमं स्थानम् इति तेन यद् पृष्टमासीत् तद् सः अलभत, सः प्राप्तवान्। अतः भवतः स्थानमपि बहुकालं यावत् तिष्ठति, माता सुनीतिः अपि तारका भूत्वा तावत् कालं दास्यति। ये मानवाः भवन्तं प्रातः सायं च कीर्तयिष्यन्ति, स्तवनं करिष्यन्ति तव, इत्येषामपि पुण्यं, महत् पुण्यं लभ्यते, तैः अपि प्राप्यते इत्युक्त्वा सः अदृश्यः भवति विष्णुः। एवं ध्रुवश्च सपदि अनुक्षणं सः अभीष्टं स्थानं, यदिष्टं स्थानम् आसीत् तद् प्राप्य इदानीमपि विराजते। तद् ध्रुवनक्षत्रमिति वयं श्रुतवन्तः। अतः प्रयत्नशीलस्य असाध्यं किमपि नास्ति इति ध्रुवचरितमिति कथायाः सारांशः। इति दश कथानां सारांशः अस्माभिः दृष्टः। अयं कक्षासरणिः अद्य समाप्यते। कोऽपि प्रश्नः अस्ति वा श्वेता भगिनी? तत् अनुप्रेषकः इति आगच्छति खलु, दृष्टिभेदः अनुप्रेषकः, अनुप्रेषकः इत्युक्ते अनुसृत्य प्रेषयति, सेण्डिङ्ग्, अन्तः गन्तुम् इच्छति स्म खलु सः, अष्टावक्रस्य कथा। अनुप्रेषणं नाम प्रेषणमेव। इदानीम् एकम् अनुसृत्य गच्छति, अनुगच्छति, अनुसृत्य गच्छति इत्यपि वक्तुं शक्यते। प्रेषयति, अनुप्रेषयति, अनुप्रेषकः इत्युक्ते यः प्रेषयति सः। तदनन्तरं ध्रुवचरितम् अत्रैव अव्ययं स्थानं प्रयच्छ इति, व्ययरहितं, तद् कदापि व्ययः समाप्तं न भवितव्यम्, अक्षय इव। अव्ययः अव्ययः, क्षयः अक्षयः इति भवति खलु, तथा अव्ययरहितम् अद् कर्चाग्बार्दु इति, आव्यय अल्ल, अव्यय, अव्यय न व्ययः, अव्यय अल्ल, आ अल्ल, अ ह्रस्वः, तदनन्तरं दयिता मीन्स् वल्लभा, दयिता इत्युक्ते वल्लभा, पत्नी, पत्नी प्रियतमा पत्नी, तावदेव भगिनि, धन्यवादः। तत्र जयराम महोदयः अस्ति वा? अस्तु, सः स्यात् कदाचित्। तद् ह्यः एतद् काचित् पृष्टवती ह्यः शर्मिष्ठा इति, शर्म इत्युक्ते सुखम् इति अर्थः संस्कृते। तत्र हिन्दी मध्ये शर्मयाति इति लज्जा इत्यर्थे भवति, अत्र शर्म, एतद् बुद्धचरितेपि कदाचित् आगच्छति, सः एवं शर्म न लेभे इति, सुखं न प्राप्तवान्, शर्मिष्ठ, तत्र शर्म इत्यस्य सुखम् इत्यर्थः। ओ सो सुखम्
आम् असुख सुखिनी इति वक्तुं शक्यते प्रायः. शर्मा इत्युक्ते तत्र हिन्दीभाषायां लज्जा इति, नाच्के इति अर्थे अस्ति हिन्दीभाषायां. सुखं यस्यां सुखं प्राप्नोति इत्यर्थे स्यात् शर्मिष्ठा इति. शर्मा सुखं सुखदा, शर्मदा इत्युक्ते ददाति इति भवति, किन्तु अत्र सुखेन तिष्ठति, सुखिनी इति वक्तुं शक्यते. अथवा अत्र कापि पृच्छति लघुपरीक्षा कदा भविष्यति इति, ते सूचयन्ति प्रायः 15th अनन्तरं यदा कदापि परीक्षा भविष्यति. अहम् अद्य वदामि इति उक्तवती आसम्, एकक्षणं दयनम्. सुष्मा रक्षांसि, रक्षांसि राक्षसाः. रक्षः इति नपुंसकलिङ्गं, रक्षः रक्षसि रक्षांसि, राक्षसाः इति अर्थः. पदं नपुंसकलिङ्गं किन्तु राक्षसाः इत्यर्थः. प्रातिपदिकं रक्षस, रक्षस यथा वचः, वचः वचसि वचांसि, मनः मनसि मनांसि, तद्वद् रक्षः रक्षसि रक्षांसि. धन्यवादः. अत्र सामान्यतः ह्यः अपि उक्तं तत्र परीक्षायां सामान्यतः पर्यायपदम् अथवा विरुद्धपदं, समूहेतरपदम् अथवा कथायाम् आगतानि वाक्यानि तदनुसृत्य प्रश्नाः भविष्यन्ति. सरलप्रश्नाः एव भवन्ति, एवं प्रबन्धात्मकम् उत्तरं तादृशं न भविष्यति. अन्य कोऽपि प्रश्नः, कः प्रश्नः भविष्यति इति तु न ज्ञायते. वयं 50 प्रश्नाः भविष्यन्ति. इतोपि एकदा वयं तु प्रायः समारोपे मिलामः. एवम् अत्र कक्षा सरणिः अत्र समाप्ता. समयः अभवत्, तथापि एकः कोऽपि पृच्छतु अस्ति चेत् कृपया. षड्वादनम् अभवत्.